वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु देव सर्वकार्येषु सर्वदा। भगवतो ब्रह्मरूपाय अग्रतो मध्यतो विष्णुरूपिणे अग्रतो शिवरूपाय रुद्रराजाय ते नमः। गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलस्मिन् सन्निधिं कुरु। शुक्लाम्बरधरं शशिवरणं चतुर्भुज प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। मृत्युञ्जयाय रुद्राय नीलकण्ठाय शम्भुवे अमृतेशाय सर्वाय महादेवाय ते नमः। पूजाय राघवेन्द्राय सत्यधर्मरताय च भजतां कल्पवृक्षाय नमतां कामधेनवे। ॐ भूर्भुवः स्वः सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ಸ್ಟಾರ್ಟ್. ಸಮುದ್ರ ವಸನೆ ದೇವಿ ಪರ್ವತ ಸ್ತನಮಂಡಲೆ ವಿಷ್ಣು ಪತ್ನಿ ನಮಸ್ತುಭ್ಯ ಪಾದಸ್ಪರ್ಶ ಕ್ಷಮಸ್ವ ಮೇ. ಸಹನಾ ಭವತು ಸಹನೌ ಭುನಕ್ತು ಸಹ ವೀರ್ಯಂ ಕರವಾವಹೈ ತೇಜಸ್ವಿನಾವಧೀತಮಸ್ತು ಮಾ ವಿದ್ವಿಷಾವಹೈ. ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ. ಸ್ಟಾರ್ಟ್. कराग्रे वसते लक्ष्मी, करमध्ये स्थिते गौरी, ಏಯ್. मध्ये सरस्वती, करमूले स्थिते गौरी, प्रभाते।